श्री गुरुभ्यो नमः। प्रत्ययग्रहणे च अपञ्चम्याः इत्यस्य द्वितीयकक्ष्या इति अत्र इतः पूर्वं शतासील् ऋलुटोः इति विषये विचारः प्रस्तुतः। तत्र पञ्चम्यन्तं पदं नास्ति किल, अतः तत्र उभयोः अपि अंशयोः उपस्थितिः भवेत् इति पृष्टवान्। इत्युक्ते ऋलुटोः इत्यत्र त्रयः प्रत्ययाः सन्ति, तत्र एकं स्वीकृत्य विचारं कुर्मः। लृटि स्या इत्युक्ते लृट् प्रकृत्यादिक लृट् प्रत्ययान्ते परे पूर्वत्र स्या इति विकरणप्रत्ययः इत्यर्थः स्यात्। तर्हि भविष्यति इति एतादृशं किं विद्यते? लृट् प्रकृत्यादिक लृट् प्रत्ययान्तम् एतस्मिन् परे पूर्वत्र विद्यमानस्य स्या इति इत्युक्ते इष्टं न सिद्ध्यति, अनिष्टं सिद्ध्येत्। अतः किमुक्तं? सत्यं पञ्चम्यन्तं पदं यद्यपि अत्र साक्षात् नास्ति, तथापि लृलुटोः इति सप्तमी निर्देशः विद्यते। सप्तमी इति परसप्तमी इति वयं वदामः। तर्हि लृटि प्रत्यये परे इत्युक्ते कस्मात् परे इति नियमेन अवध्याकाङ्क्षा। इत्युक्ते किन्निरूपितपरत्वं लृट् प्रत्यये विद्यते इति तदर्थं कश्चन शब्दः अवधित्वेन पूर्व अवधित्वेन निर्देष्टव्यः। सः कः? धातुः एव भवितुमर्हति। किं कारणं? धातोः परत्र एव किल लृट् एते लकाराः विहिताः, एवञ्च धातोः इति उपस्थितं भवति। अतः पञ्चम्यन्तं पदम् उपस्थितं भवति इति कारणात् तदन्त इति अंशः न उपस्थितः। इदानीं प्रत्ययग्रहणे च अपञ्चम्याः इत्येव किल परिभाषा, एवञ्च पञ्चम्यन्तं विद्यते इति कारणात् पञ्चम्याः परत्र, पञ्चम्याः इत्युक्ते धातोः इति पञ्चम्यन्तात् परत्र कः उपादीयते? लृट् इति प्रत्ययः उपादीयते। इत्युक्ते पञ्चम्यन्तं लृट् प्रत्ययनिष्ठं परत्वं निरूपयितुं, लृट् प्रत्ययनिष्ठं परत्वं निरूपयितुं नियमेन धातोः इति पञ्चम्यन्तं पदम् आवश्यकम् इति कृत्वा पञ्चम्यन्तात् परत्र एव प्रत्ययः गृहीतः इति कारणात् अत्र अनया परिभाषया तदादि इति अंशस्य उपस्थितिः न, तदादि इति अंशस्य एव उपस्थितिः, तदन्तांशस्य उपस्थितिः न भवति। तद्वदति स्यतासील् ऋलुटोः इत्यादौ ऋलुटोः परयोः इत्यर्थे नियमेन अवधि साकाङ्क्षत्वेन उपस्थितधातोः इत्यस्य अवधित्वेन अन्वयात् न तदन्तविधिः। तर्हि किं भवति? तदादेः धातोः इत्युक्ते लृट् प्रत्ययः यस्मात् धातोः विहितः तद्धात्वादिक तत्प्रकृत्यादिकशब्दात् परत्र लृट् प्रत्यये परे, एवञ्च तदादि इति अंशस्य उपस्थितौ न दोषः, तदन्तांशस्य उपस्थितिः न भवति। किं कारणं? पञ्चमी निर्देशस्य तत्र आवश्यकत्वात्। हल्ङ्याभ्यः इत्यादौ तु न दोषः, तत्र कस्मात् इति नियत अवध्याकाङ्क्षायाः अभावेन पञ्चम्यन्तस्य प्रत्ययविशेषणत्व अभावात्। इदानीम् अन्यः हल्ङ्याभ्यः इति विद्यते। तत्र हल् इति ङि इति आप् इति त्रयः निर्दिष्टाः पूर्व अवधित्वेन। अस्माभिः उदाहरणं तस्मिन् दिने दृष्टं। तत्र ङन्तं किम् इत्युक्ते नदी इति, हल्ङ्याभ्यः दीर्घात्। इदानीं नदी इति तत्र ङि कथं विद्यते इत्युक्ते दीर्घः विद्यते, एवञ्च दीर्घङन्तात्, दीर्घङन्तं किं? नदी इति। तस्मात् परत्र सूतीसि अपृक्तं हल्, सु इत्यस्य केवलं सकारः अवशिष्यते, सः अपृक्तं विद्यते, एवञ्च तस्य लोपः भवति। नदी स इत्यत्र सकारलोपे नदी इति रूपं सिद्ध्यति। हल्ङ्याभ्यः दीर्घात् सुतिस्य पृक्तं हल् इति। इदानीं पश्यतु, तत्र ङि इत्यस्य ङि प्रकृत्यादिक ङन्ते इत्येव अर्थः। आप् इत्यस्य आप् प्रकृत्यादिक आबन्ते। किं कारणं? हल् इति न प्रत्ययः, अपितु ङि इति सामान्यनिर्देशः। ङीप् ङीष् ङीन् इति त्रयाणामपि प्रत्ययानां सामान्यनिर्देशः। आप् इति टाप् डाप् चाप् इति त्रयाणामपि प्रत्ययानां सामान्यनिर्देशः। एवञ्च प्रत्ययग्रहणमेव तत्। अतः प्रत्ययग्रहणमस्ति इति कारणात् वयं किं कुर्मः?
ङी प्रकृत् हल् ङाभ्यः इति पञ्चमी विद्यते किल एकं स्वीकृत्य विचारं कुर्मः ङी प्रकृत्यादिकं ङन्तात् इति स्वीकुर्मः ङी प्रकृत्यादिकं ङन्तं किम् इत्युक्ते अत्र नदी एव ङी प्रकृत्यादिकं ङन्तं विद्यते परत्र सु इत्यस्य लोपः भवतु तत्रापि ङी इत्युक्ते तत्रापि कुत्र शतासील् ऋलुटोः इत्यत्र लृ इति प्रत्ययः निर्दिष्टः लृट् इति लृ इति शब्देन लृट् प्रत्ययः निर्दिष्टः तत्र प्रत्ययः निर्दिष्टः इति कारणात् अस्माभिः तदादि इति अंशः स्वीकृतः किल शतासील् ऋलुटोः इत्यत्र तद्वत् अत्रापि हल् ङाभ्यः इति ङी इति निर्देशः अस्ति एवञ्च अत्रापि तदादि इति अंशः उपस्थितः भवति किं कारणं तत्र प्रत्ययविषये अस्माकम् आकाङ्क्षा लृट् इत्युक्ते प्रत्ययः परश्च प्रत्ययः परत्र एव भवति तर्हि कस्मात् परत्र भवति इत्येवम् आकाङ्क्षा भवति एवञ्च कस्मात् परः प्रत्ययः इति आकाङ्क्षायां तद् उपशान्तये अस्माभिः पञ्चम्यन्तं पदं किञ्चित् प्रयोक्तव्यम् अथवा स्वीकर्तव्यम् एवञ्च पञ्चम्यन्तनिर्देशः विद्यते एवञ्च तदादि इति अंशः एव उपस्थितः भवति एवञ्च तदन्तांशः न उपस्थितः भवति इत्येवं रीत्या इतः पूर्वं वर्णनं कृतं तद्वद् अत्रापि सः पृच्छति ङी इति अयमपि प्रत्ययः तर्हि प्रत्ययः कस्मात् ङी प्रत्ययः परत्र इति आकाङ्क्षा भवति तर्हि ताम् आकाङ्क्षां शान्तयितुं किं वक्तव्यं पञ्चम्यन्तं पदं वक्तव्यं तर्हि अत्रापि तदादि इति अंशः एव उपस्थितः भवति तदन्तांशः न उपस्थितः भवति तर्हि हल् ङाभ्यः इत्यत्र अस्माभिः इदानीं कथम् अर्थः वर्णितः ङी प्रकृत्यादिकं ङन्तात् इति किल उक्तं तथा न भवति ङन्त इति अंशः एव न उपस्थितः भवति तदुक्तरीत्या अनया परिभाषया तर्हि एवञ्च ङन्त इति अर्थः एव न सम्भवति ङन्त इति अर्थः कदा भवति तदन्तांशोऽपि यदा उपस्थितः भवति तदानीमेव ङन्त इति अंशस्य उपस्थितिः तदानीं ङी प्रकृत्यादिकं ङन्तात् सु लुप्यते इत्येवं भवति एवं वर्णनं क्रियते कार्यं साध्यते परन्तु तत् कथं साध्यते तद् असाधु किल इत्यतः पृच्छति तदानीं नागेशः वदति सत्यं ऋलुट् इति सोऽपि प्रत्ययनिर्देशः ङी इति अयमपि प्रत्ययनिर्देशः प्रत्ययः परत्र एव भवेत् ऋलुट् इति तेऽपि प्रत्ययाः परत्र एव भवेयुः ङी इति अयमपि प्रत्ययः परत्र एव भवेत् प्रत्ययः परश्च इति नियमः विद्यते इति कारणात् परन्तु पश्यतु तत्र सप्तमी निर्देशः विद्यते लृलुटोः इति सप्तमी निर्देशः प्रत्ययः सामान्यतया परत्र भवति इति सामान्यतया ज्ञानं प्रत्ययः परश्च इति सूत्रेण भवति प्रत्ययः वा तर्हि सः परत्र एव भवेत् सः परः एव इति सामान्यतया ज्ञानं भवति सामान्यतया कस्मात् सः परः इति सामान्यतया आकाङ्क्षा भवितुमर्हति नियमेन आकाङ्क्षा कदा इत्युक्ते लृटि लुटि च प्रत्यये परे इत्युक्ते अयं प्रथममेव अयं परः एव प्रत्ययः इत्युक्ते अयं परः एव तादृशप्रत्यये परे इति पुनः परत्वं बोधयितुं यदा सप्तमी विभक्तिः प्रयुज्यते तदानीं कस्य अपेक्षया परः इतः पूर्वं तावत् तत्र कामपि प्रकृतिं पूर्वत्वेन आश्रित्य प्रत्ययः अयं प्रत्ययत्वात् अयं परत्र भवेत् इति सामान्यतया आकाङ्क्षा भवेत् सामान्यतया ज्ञानं भवितुमर्हति इदानीं तावत् विशेषेण लृलुटोः इति सप्तमी निर्देशः विद्यते इति कारणात् परत्र विहितयोः लृलुटोः प्रत्यययोः परयोः इति एवञ्च तादृशप्रत्ययनिष्ठं परत्वं निरूपयितुं नियमेन अवध्याकाङ्क्षा विद्यते कुत्र लृलुटोः इत्यत्र हल्ङ्याभ्यः इत्यत्र यद्यपि प्रत्ययनिर्देशः स च परः एव इति सामान्यतया ज्ञातत्वात् सप्तमी निर्देश अभावात् कस्मात् परः इति नियमेन अवध्याकाङ्क्षा अत्र नास्ति इति कृत्वा अत्र इत्युक्ते हल्ङ्याभ्यः इत्यत्र ङी आब् विषये पञ्चमी निर्देशस्य पञ्चम्यन्तपदस्य न उपस्थितिः एवञ्च
पञ्चम्यन्तात् परत्र एव इदानीं कः प्रश्नः शतासील् ऋलुटोः इत्यत्र सूत्रे पञ्चम्यन्तं पदं नास्ति तथापि धातोः इति पञ्चम्यन्तं पदम् अस्माभिः यथा स्वीकृतं तद्वत् हल्ङ्याभ्यः इत्यत्रापि ङी इति प्रत्ययनिर्देशः अस्ति आव् इत्यपि एवञ्च अत्र पञ्चम्यन्तनिर्देशः नास्ति हल्ङ्याभ्यः इति सः अन्यः तं त्यजतु ङी इत्यत्र तावत् पञ्चम्यन्तनिर्देशः नास्ति तथापि कस्मादयं ङी विहितः प्रातिपदिकात् तत्र यथा वा धातोः इति पदं स्वीकृतं तद्वत् प्रातिपदिकात् इति किञ्चित् पञ्चम्यन्तं पदं स्वीकृत्य ततः परं पञ्चम्यन्तं पदं स्वीकृतम् इति कारणात् तदाद्यंशः एव उपस्थितः भवति तदन्तांशः न उपस्थितः भवति इति वक्तव्यं तर्हि ङी इत्यस्य ङन्त इति अर्थवर्णनम् असाधु किल इति सः पृच्छति तदानीं नियमेन अवध्याकाङ्क्षा नास्ति इति कारणात् अत्र पञ्चम्यन्तं न उपस्थितं भवति तर्हि इयं परिभाषा न उपस्थिता भवति तर्हि ङी इत्यस्य ङी प्रकृत्यादिकङन्त इत्येव अर्थः तद्वदति हल्ङ्याभ्यः इत्यादौ तु न दोषः तत्र कस्मात् इति नियत अवध्याकाङ्क्षा आकाङ्क्षा सामान्य आकाङ्क्षा नियत आकाङ्क्षा इति विद्यते नियमेन अवध्याकाङ्क्षायाः अभावेन पञ्चम्यन्तस्य प्रत्ययविशेषणत्व अभावात् एवञ्च पञ्चम्यन्तं सः एवम् इच्छति प्रातिपदिकात् इति पञ्चम्यन्तम् एकं स्वीकृत्य तादृशपञ्चम्यन्तं तावत् अत्र विशेषणं भवतु तथा इच्छति तत् नास्ति इति वदति पञ्चम्यन्तस्य प्रत्ययविशेषणत्व अभावात् किञ्च हल्ङ्याभ्यः इति विद्यते किल हल्ङ्याभ्यः अन्यः अपि विषयः सूतीसि अपृक्तं हल् इति सु इति निर्दिश्यते सु इति प्रत्ययः किल एवञ्च सु इति प्रत्ययः निर्दिष्टः इति कारणात् अत्रापि किं भवति अत्र हल्ङ्याभ्यः इति पञ्चम्यन्तं निर्दिष्टम् इति पृच्छति तदानीं किम् उत्तरम् इत्युक्ते शतासील् ऋलुटोः इत्यत्र ऋलुटोः इति ऋलुट् इति तदपि प्रत्ययः हल्ङ्याभ्यः दीर्घात् सूतीसि इति एतदपि प्रत्ययः एतत् सर्वं प्रत्ययः एव तत्र एतदुभयं यद्यपि प्रत्ययरूपं तथापि तत्र ऋलुटोः इति सप्तमी निर्देशः अस्ति अत्र सूतीसि अपृक्तं हल् इति प्रथमानिर्देशः एव अस्ति प्रत्ययत्वं यत्रपि उभयत्र समानं तथापि सप्तमीनिर्देशः प्रथमानिर्देशः विद्यते इति भेदः यत्र सप्तमीनिर्देशः तत्र सः प्रत्ययः नियमेन परत्र एव भवेत् इति अर्थस्य ज्ञातत्वात् किन्निरूपितपरत्वम् इति आकाङ्क्षा नियमेन भवेत् अत्र तावत् अत्र सूतीसि अपृक्तं हल् इत्यत्र कस्मात् सूतीसि इति नियमेन अवध्याकाङ्क्षा न भवति किं कारणम् इत्युक्ते तत्र अयं सु परभूतः सु इति तथा नास्ति तत्र तावत् परभूतः यदा लृट् प्रत्ययः परत्र विद्यमानः यदा लुट् प्रत्ययः इत्येवं रीत्या तत्र अर्थः ज्ञातः किमर्थं ज्ञातः इत्युक्ते सप्तमीनिर्देशात् ज्ञातः तथा अत्र सप्तमीनिर्देशः नास्ति इति कारणात् पञ्चमी नियमेन अवध्याकाङ्क्षा न भवति इति कारणात् अत्र तावत् पञ्चम्यन्तस्य पदस्य उपस्थितिः नास्ति एवञ्च सूत्रे हल्ङ्याभ्यः इति यद्यपि पञ्चमीनिर्देशः अस्ति तथापि तत् किं भवति तदादि इति अंशः उपस्थितः भवति तर्हि हल्ङ्याभ्यः इति विद्यते किल तत्र नदीसु इति एव अस्माभिः उदाहरणं दत्तं तर्हि तदादेः ञन्तात् परत्र विद्यमानः सु लुप्यते तदादि शब्दस्य कः अर्थः सुप्रत्ययस्य या प्रकृतिः सुप्रत्ययस्य का प्रकृतिः इति पृष्टे नदी इत्येव प्रकृतिः नदी इति ञन्तं विद्यते इति कारणात् ज्ञाप्रातिपदिकात् सौजसमौट् इति ञन्तात् सु साक्षात् विहितः एवञ्च तदादिशब्दस्य सुप्रकृत्यादिकात्
सुप्रकृत्यादिकशब्दस्वरूपं किं शब्दः कः नदी इति तच्च कथं विद्यते ञन्तं विद्यते कीदृशञ्ञन्तं दीर्घञ्ञन्तं विद्यते न तु ह्रस्वञ्ञन्तं नदी इति दीर्घः एव किल एवञ्च दीर्घञ्ञन्तात् तदादेः परत्र विद्यमानस्य तस्य कः लोपः भवति इति सूत्रार्थः हल्याभ्यः इत्यादौ तु न दोषः तत्र कस्मात् इति नियत अवध्याकाङ्क्षायाः अभावेन पञ्चम्यन्तस्य प्रत्ययविशेषणत्व अभावात् पञ्चम्यन्तं किं नी इति तत्र प्रत्ययविशेषणत्वं नाम लृलुटोः इत्यत्र धातोः लृलुटोः इत्युक्ते धातु निरूपितपरत्वं कस्य स्यात् लृट् प्रत्ययस्य स्यात् इति तथा अत्र नास्ति इत्युक्ते नियमेन अवध्याकाङ्क्षा नास्ति इत्यर्थः वस्तुतः अत्रापि पञ्चम्यन्तात् परतः परः एव प्रत्ययः निर्दिष्टः पञ्चम्यन्तस्य प्रत्ययविशेषणत्व अभावात् अङ्गसंज्ञासूत्रे तु तदादेः प्रत्यये परे इत्यर्थे पञ्चम्यन्तस्य विशेषणत्वं स्पष्टमेव इदानीम् अङ्गसंज्ञासूत्रे प्रत्यये परे इत्यर्थे तदादेः पञ्चम्यन्तस्य विशेषणत्वं स्पष्टमेव कुत्र यस्मात् प्रत्ययविधिः तदादि प्रत्यये अङ्गम् इति विद्यते यस्मात् प्रत्ययविधिः तदादि प्रत्यये अङ्गम् इदानीं यस्मात् प्रत्ययविधिः इति विद्यते तत्र यस्मात् इति यच्छब्देन प्रकृतिः गृह्यते एवञ्च यस्मात् प्रकृतिभागात् प्रत्ययः विधीयते तस्मिन् प्रत्यये परे इत्युक्ते तत्र पश्यतु यस्मात् प्रत्ययविधिः तदादि प्रत्यये इति तत्रापि सप्तम्यन्तं पदम् इत्युक्ते सप्तमी विभक्तिः श्रूयते तर्हि तत्र प्रत्ययः कीदृशः स्यात् परः स्यात् यदि प्रत्ययः परः स्यात् तर्हि कस्मात् परः इति आकाङ्क्षा नियमेन भवति तर्हि कस्मात् परः इति आकाङ्क्षां तावत् शमयितुं पञ्चम्यन्तं पदम् अवश्यम् अपेक्ष्यते एवञ्च पञ्चम्यन्तं पदं तत्र प्रत्ययं प्रति विशेषणं भवति इति कारणात् तत्र तदादि इति अंशः एव उपस्थितः भवति अङ्गसंज्ञासूत्रे तु प्रत्यये परे इत्यर्थे पञ्चम्यन्तस्य विशेषणत्वं स्पष्टमेव एवञ्च तत्र तदादि इति अंशः इत्युक्ते पुनः तत्र चिन्तयन्तु यस्मात् प्रत्ययविधिः तदादि प्रत्यये अङ्गम् इति विद्यते किल तत्र प्रत्यये इति विद्यते तत्रापि प्रत्यये इति प्रत्ययनिर्देशः प्रत्यय इति शब्देन प्रत्ययनिर्देशः विद्यते एवञ्च तस्यापि प्रत्ययप्रकृत्यादिकप्रत्ययान्ते इत्यर्थं कर्तुं शक्नुमः पुनः वदामि यस्मात् प्रत्ययविधिः यस्मात् प्रकृतिभागात् कश्चन प्रत्ययः विहितः प्रत्यये तादृश प्रत्यये इति तत्र प्रत्ययनिर्देशः एवञ्च प्रत्ययप्रकृत्यादिकप्रत्ययान्ते परे पूर्वस्य यस्य कस्यापि अङ्गसंज्ञा भवेत् अन्यस्य कस्यापि इदानीं वस्तुतः अस्माकम् अङ्गसंज्ञा कुत्र इष्टा एकत्र चिन्तयन्तु रामः इति राम इति यस्मात् राम इत्यस्मात् प्रकृतिभागात् प्रत्ययविधिः कः विहितः इदानीं सु इति विहितः तदादि इत्युक्ते राम इत्यादिकशब्दस्वरूपं विद्यते किल तत् प्रत्यये सु इति प्रत्यये परे अङ्गम् इति राम इत्यस्य अङ्गम् इति संज्ञा उदाहरणार्थं वदामि सः किं वदति न तथा न यस्मात् प्रत्ययविधिः इत्युक्ते राम इत्यस्मात् सु इति प्रत्ययः विहितः किल आम् तदादि इत्युक्ते तादृशप्रकृत्यादिकः प्रत्यये इत्यत्र प्रत्यये इति विद्यते इति कारणात् प्रत्ययप्रकृत्यादिकप्रत्ययान्ते परे इत्युक्ते अन्यः कोऽपि प्रत्ययप्रकृत्यादिकप्रत्ययान्तः यदा परत्र विद्यते तदानीमेव अस्य अङ्ग इति संज्ञा इति किल स्यात् इति सः चिन्तयति इत्युक्ते संक्षेपेण यदि वक्तव्यम् अङ्गसंज्ञासूत्रे प्रत्यये इति शब्देन प्रत्ययः निर्दिष्टः इति
कारणात् तत्र प्रत्यये इति शब्दस्य प्रत्ययप्रकृत्यादिकप्रत्ययान्ते परे इत्येवमेव किल अर्थः स्वीकर्तव्यः इति पृच्छति। तदानीं वदति तत्र पञ्चम्यन्तस्य विशेषणत्वं स्पष्टमेव। किं कारणम् इत्युक्ते तत्र केवलं प्रत्ययस्य प्रत्ययः प्रत्ययात् इत्येवं रीत्या न निर्देशः। प्रत्यये इति सप्तम्यन्ते निर्देशः। यदा सप्तम्यन्ते निर्देशः तदानीं प्रत्ययः परत्र स्यात् इत्यर्थः। प्रत्ययः यदि परत्र स्यात् यत्किञ्चित् निरूपितपरत्वं स्यात् इति नियमेन पूर्व अवध्याकाङ्क्षा भवेत्। तदानीं नियमेन पञ्चम्यन्तं पदम् उपस्थितं भवेत्। तर्हि यस्मात् प्रत्ययविधिः तदादि इति यद्यपि तदादि इति प्रथमान्तं पदं विद्यते, तदादिम् उद्दिश्य अङ्गमिति संज्ञा विधीयते, तथापि तदादेः प्रत्यये परे तदादि अङ्गसंज्ञम् इति अर्थः स्वीकर्तव्यः। तदादेः इत्युक्ते राम इत्यस्मात् प्रत्यये परे सु इति प्रत्यये परे। किं कारणं तत्र प्रत्यये इति सप्तमी विद्यते। तत्र पूर्व अवध्याकाङ्क्षां नियमेन अवध्याकाङ्क्षा या जाता तां पूरयितुं पञ्चम्यन्तं पदं किञ्चित् अपेक्ष्यते एव। तदेव पञ्चम्यन्तं तावत् तदादेः इत्येवं रूपम्। एवञ्च स्पष्टमिति वक्तव्यं यस्मात् प्रत्ययविधिः तदादेः प्रत्यये परे तदादि अंगसंज्ञं स्यात् इत्येवं वक्तव्यं। तर्हि तत्रापि तदादेः इति पञ्चम्यन्तं पदम् अपेक्षते इति कारणात् किमर्थं प्रत्ययनिष्ठ परत्वं निरूपयितुं तदादेः इति पञ्चम्यन्तं पदम् आवश्यकमिति कारणात् पञ्चम्यन्तात् परत्र एव प्रत्ययः इत्युक्ते प्रत्ययशब्देन प्रत्ययः निर्दिश्यते इति कारणात् तत्रापि तदन्तांशः न उपस्थितः भवति। अत एव राम इति अन्यत्र सर्वत्र तावत् अंगसंज्ञा तत्फलं च सिद्ध्यति। अंगसंज्ञासूत्रे तु तदादेः प्रत्यये परे इत्यर्थे पञ्चम्यन्तस्य विशेषणत्वं स्पष्टमेव। अत एव उत्तमैकाभ्याम् इत्यादि निर्देशाः सङ्गच्छन्ते। अन्यथा किं भवति तत्र उत्तमैकाभ्याम् इति उत्तम एकाभ्याम् इति विद्यते किल। वस्तुतः तत्र किं भवति उत्तम एकाभ्याम् इत्यत्र इतः पूर्वं मया किञ्चित् प्रस्तुतं। तत्र अङ्गसंज्ञा कस्य भवेत् इत्युक्ते प्रत्ययप्रकृत्यादिकप्रत्यये परे पूर्वस्य यस्य कस्यापि अङ्गसंज्ञा भवेत् इत्यर्थः। तर्हि एकाभ्याम् इति विद्यते। तत्र अङ्गसंज्ञायां सत्यामेव किं भवति तत्र सुपिच इति सूत्रेण दीर्घः भवितुमर्हति। एकाभ्याम् इत्यत्र एकाभ्याम् इति विद्यते। यस्मात् प्रत्ययविधिः एक इत्यस्मात् भ्याम् इति प्रत्ययः विधीयते। तदादि इत्युक्ते एक इति एतत् अङ्गसंज्ञकं भवति इति अङ्गसंज्ञा। तदनन्तरमेव सुपिच इति सूत्रेण दीर्घे कृते एकाभ्याम् इति सिद्ध्यति। इतः पूर्वं यथा विचारः प्रस्तुतः कः विचारः यस्मात् प्रत्ययः विधीयते तादृशप्रत्ययप्रकृत्यादिकप्रत्ययान्ते परे पूर्वस्य अंगसंज्ञा इत्युक्ते किं भवति तत्र एक इत्यस्य अंगसंज्ञा न भवति। किं कारणं परत्र भ्याम् इति केवलप्रत्ययः विद्यते। वस्तुतः एक इत्यस्य अंगसंज्ञा कदा भवति इत्युक्ते उत्तरत्र अन्यत् किमपि स्यात् इत्युक्ते एक रामभ्याम् इति स्यात्। तथा न भवति वदामि। एक रामभ्याम् इति स्यात्। तदानीम् एकापेक्षया रामभ्यां कथं विद्यते इत्युक्ते प्रत्ययप्रकृत्यादिकप्रत्ययान्तं विद्यते इति कारणात् तदानीमेव एक इत्यस्य का संज्ञा स्यात् अङ्गसंज्ञा स्यात्। तर्हि अन्यथा अङ्गसंज्ञा न स्यात्। परन्तु एकाभ्याम् इत्यत्र यदि अङ्गसंज्ञा न स्यात् तर्हि सुपिच इति दीर्घः न स्यात्। यदि सुपिच इति दीर्घः न तर्हि उत्तम एकाभ्याम् इति कथं वा निर्देष्टुं शक्नोति पाणिनिः। सः निर्दिशति एकाभ्याम् इति निर्दिशति। निर्देशात् किं ज्ञायते तत्र दीर्घः आगतः। कः दीर्घः सुपिच इति दीर्घः। सुपिच इति दीर्घः कदा भवति एक इत्यस्य अङ्गसंज्ञायां सत्यामेव। एक इत्यस्य अङ्गसंज्ञा कदा भवति इत्युक्ते प्रत्ययग्रहणे यस्मात् प्रत्ययविधिः तदादि प्रत्ययङ्गम् इति अङ्गसंज्ञासूत्रे प्रत्ययशब्देन केवलः प्रत्ययः एव ग्राह्यः।
प्रत्यये परे इत्यत्र तेन प्रत्ययशब्देन भ्याम् इति अयमेव ग्राह्यः। तेन प्रत्ययशब्देन भ्याम् इति अयं कदा ग्राह्यः? यदा तावत् तदन्तांशः न उपस्थितः भवति। तदन्तांशः कदा उपस्थितः न भवति इत्युक्ते अत्र पञ्चमी निर्देशः यदा कृतः, पञ्चमी निर्देशः अत्र कथं निर्दिष्टः स्यात् इत्युक्ते प्रत्यये परे इति प्रत्ययनिष्ठपरत्वं निरूपयितुं तत्र किञ्चित् पदम् अपेक्ष्यते इति एतादृशरीत्या तदादेः इति पञ्चम्यन्तं पदं यदा स्वीकुर्मः तदानीमेव एतत् सर्वं ज्ञायते। एतत् सर्वं यदा स्वीक्रियते तदानीमेव उत्तमैकाभ्याम् इति निर्देशः साधुः भवति। एवं च पञ्चम्यन्तात् परत्र यदा प्रत्ययः गृह्यते कार्यान्तरविधानाय तत्र तदादीत्यंशः उपस्थितः भवति। तादृशपञ्चम्यन्तं यद्यपि सूत्रे नास्ति तथापि प्रत्ययान्तरनिष्ठपरत्वं निरूपयितुं यदि पञ्चम्यन्तम् अपेक्षते तत् स्वीकार्यमेव। यत्र सूत्रे पञ्चम्यन्तं विद्यते तथापि तादृशपञ्चमी निर्देशस्य फलं किमपि नास्ति इत्युक्ते उत्तरत्र प्रत्ययनिष्ठपरत्वादिकं निरूपयितुम् अयं पञ्चमी निर्देशः आवश्यकः इति नास्ति, तत्र तदाद्यंशः उपस्थितः भवति इति अस्याः परिभाषायाः प्रवृत्तिः भवति इति विचारः नैव कर्तव्यः। एतत् सर्वं तदनन्तरम् उत्तरपदाधिकारे प्रत्ययग्रहणे न तदन्तग्रहणम् इति एका परिभाषा। इदानीम् अलुगुत्तरपदे इति उत्तरपदे इति एकः अधिकारः उत्तरपदाधिकारः। तस्मिन् अधिकारे यदा प्रत्ययः गृह्यते तदानीं तदन्तग्रहणं नास्ति इति परिभाषा वदति। ननु एवं कुमारी ब्राह्मणी रूपा इत्यादौ घरूपकल्पचेलड् इति ह्रस्वापत्तिः अत आह। इदानीं ब्राह्मणी रूपा इति विद्यते, तदानीं रूपपिति प्रत्ययः ञः अनेकाचः ह्रस्वः घरूपकल्पचेलड् ब्रुव इति सूत्रेण अनेकाचः ञः इति विद्यते। ङी प्रकृत्या इदानीं रूपप्रत्ययः परत्र स्यात्, ङी प्रकृत्यादिकं ञन्तं पूर्वत्र स्यात्, तच्च कथम् अनेकाच् स्यात्, तदानीं तस्य ह्रस्वः। ब्राह्मणी रूपा इति विद्यते। इदानीं ब्राह्मणी इति कथं विद्यते? ङी प्रकृत्यादिकं ञन्तं विद्यते ब्राह्मणी। रूपा इति रूपप्रत्ययः विद्यते। एवञ्च इदानीं ह्रस्वः, ह्रस्वे कृते ब्राह्मणी इत्यस्य ह्रस्वे कृते ब्राह्मणी रूपा इति इष्टम्, इदमेव इष्टं रूपं। तत्र घरूपकल्पचेलड् ब्रुवगोत्र इति सूत्रेण ह्रस्वः विधीयते, एवं जातं ब्राह्मणी रूपा इति। तत्र प्रश्नः, रूपमिति प्रत्ययः किल? आम्, त्वया प्रत्ययग्रहणे प्रत्ययप्रकृत्यादिकप्रत्ययान्तः ग्राह्यः इति किल त्वया अर्थः वर्णितः आदौ? आम्। तर्हि रूपपि परे इत्यस्य रूपप्रकृत्यादिकरूपबन्ते परे इति किल अर्थः वर्णनीयः। तथा सति किं भवति? कुमारी ब्राह्मणीरूपा इति एकः प्रयोगः। तत्र पश्यतु, ब्राह्मणीरूपा इति अयं शब्दः रूपप्रकृत्यादिकरूपबन्तः। अस्मिन् परे ब्राह्मणी इति अयं शब्दः विद्यते किल, सः अनेकाच् विद्यते, ङी प्रकृत्यादिकं ञन्तः विद्यते, एवञ्च तस्य ह्रस्वः स्यात्। तर्हि कुमारी ब्राह्मणीरूपा इति दीर्घः अस्माकम् इष्टः, तत्र कुमारी इति तत्र ह्रस्वः स्यात्, सः न इष्टः। तर्हि कः प्रश्नः इत्युक्ते, सर्वत्र प्रत्ययग्रहणे प्रत्ययप्रकृत्यादिकप्रत्ययान्तः इति यदि अर्थः स्वीक्रियते तर्हि घरूपकल्प इति सूत्रे रूपविषयेपि रूपप्रकृत्यादिकरूपबन्ध इति अर्थः स्वीकर्तव्यः। तर्हि एतादृशरूपप्रकृत्यादिकरूपबन्धे परे ञन्त अनेकाचः ह्रस्वः इत्युक्ते ब्राह्मणी इत्यस्य ह्रस्वः स्यात्। किं कर्तव्यम् इति पृच्छति। तदानीं वदति, अस्मिन् अधिकारे तदन्तग्रहणं नास्ति इति। उत्तरपदाधिकारे प्रत्ययग्रहणे न तदन्तग्रहणम्। कथं ज्ञायते? हृदयस्य हृल्लेख यदन्लासेषु इत्यत्र लेखग्रहणात्। तत्र पश्यतु, तस्मिन् उत्तरपदाधिकारे हृदयस्य हृत् आदेशः कदा? लेख यत् अन्लासेषु इत्यत्र विद्यते। तत्र लेख यद्यपि गृहीतं हृदयशब्दात् परत्र लेखशब्दे परे हृदादेशः, हृल्लेखः। हृदयशब्दात् अन् प्रत्यये परेपि किं भवति इत्युक्ते हार्दम् इति तत्रापि हृदादेशः।
किम् अण् इत्युक्ते एव अण् प्रकृत्यादिक अण् इति प्रत्ययः एवञ्च अण् प्रकृत्यादिक अण् प्रत्ययान्ते परे हृदादेशः लेख इति अण् प्रकृत्यादिक अण्णन्तमेव किल किमर्थं लेख इति गृहीतम् इत्युक्ते अस्मिन् प्रकरणे तदन्तग्रहणं नास्ति इति एका परिभाषा विद्यते एवञ्च तया अत्र न प्राप्तिः भवति इति अनया किं भवति इयं परिभाषा साध्यते। श्रीगुरुभ्यो नमः। इदानीम् उत्तरपदाधिकारे प्रत्ययग्रहणे इत्यत्र उत्तरपदाधिकारे प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा। एवम् एका परिभाषा स्वीकर्तव्या इत्यत्र किं प्रमाणम् इति पृष्टे सः वदति किञ्चिदिव ह्यस्तनपाठे प्रतिपादितं हृदयस्य हृल्लेख यदन्लासेषु इत्यत्र लेखग्रहणात् इति उक्तं। तत्र हृदयस्य हृद आदेशः लेख इत्यस्मिन् परे हृदयस्य हृदादेशः अण् प्रत्यये परे इति अस्ति। तद् उभयं स्वीकुर्मः। अत्र लेख इति शब्दः अण्णन्तत्वेन स्वीक्रियते। लेख इति लिख् धातोः परत्र यदा घञ् प्रत्ययः तदानीम् अपि लेख इति रूपं सिद्ध्यति। लेख लिख् इति धातोः परत्र यदा अण् प्रत्ययः यदा घञ् तदानीमपि लेख इति यदा अण् तदानीमपि लेख इति सिद्ध्यति। द्वाभ्यां प्रकाराभ्यां सिद्ध्यति। परन्तु वयं किं स्वीकुर्मः अत्र लेख इति शब्दः तावत् अण्णन्तः एव इति स्वीकुर्मः। किं कारणम् अण्णन्तत्वेन एव लेखशब्दः अभिधीयते न तु घञन्तत्वेन। अयम् एकः विषयः त्यजतु। इदानीम् अत्र आगच्छतु। कः अर्थः लेखशब्दे परे हृदयस्य हृदादेशः अण् प्रत्यये परे हृदयस्य हृदादेशः रूपं किं हृदय लेख इत्यत्र हृदादेशे हृल्लेखः इति सिद्ध्यति। हृदय अण् इत्यत्र लेखशब्द हृदादेशे हार्दम् इति रूपं सिद्ध्यति। भवतु। इदानीं प्रश्नः आक्षेपः कः इत्युक्ते सूत्रे लेख इति ग्रहणम् अण् इति ग्रहणद्वयं निर्देशद्वयं मास्तु। किं कारणं लेख इति अण्णन्तम् आम् अण् इति अण् प्रत्ययः आम् प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति त्वया एव नियमः कृतः आम् तर्हि लेख इति मास्तु हृदयस्य अण् लासयोः इत्येव अस्तु। तर्हि अण् प्रत्यये परे इत्यस्य अण् प्रत्यये परेपि हृदयस्य हृदादेशः अण् प्रत्यय प्रकृत्यादिक अण्णन्ते परेपि अण् प्रत्यय प्रकृत्यादिक अण्णन्तं किम् इत्युक्ते लेख लेख इत्येवं बहुविधं भवितुमर्हति। एवञ्च अण् इत्युक्ते अण् प्रत्ययस्यापि ग्रहणं भवति अण् प्रकृत्यादिक अण्णन्तानां बहूनां ग्रहणं भवति। तेषां बहूनां मध्ये लेख अपि अन्यतमः भवितुमर्हति। एवञ्च लेख इत्यस्मिन् परे सिद्ध्यत्येव किल किमर्थम् एवं लेख इति पृथक् गृह्णाति पाणिनिः व्यर्थं सत् तत् ग्रहणं सः निर्देशः व्यर्थः किल इति विचिन्त्यमाने पाणिनिः किं चिन्तयति प्राचीनपरिभाषा एका विद्यते उत्तरपदाधिकारे प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति। एवञ्च अयम् उत्तरपदाधिकारः कः हृदयस्य हृल्लेख इति तावत् षष्ठाध्यायस्य तृतीयपादे अलुगुत्तरपदे इति उक्तं किल। एवञ्च तृतीयपादे अस्ति। तर्हि अस्मिन् अधिकारे यदा प्रत्ययः निर्दिश्यते तदा प्रत्ययः एव अर्थत्वेन ग्राह्यः प्रत्ययान्तः अर्थत्वेन न ग्राह्यः इति प्राचीनपरिभाषा अस्ति अथवा इयं परिभाषा अस्ति। तर्हि यदा प्रत्ययग्रहणपरिभाषा अस्ति इति विश्वासेन अहं सूत्रे लेख इति न निर्दिशामि तर्हि लेख हृदय इति प्रातिपदिकात् अण् प्रत्यये परे हृदयस्य हृदादेशः सिद्ध्यति। अण् प्रकृत्यादिक अण्णन्तः इत्यर्थः अत्र न प्रसरति। किं कारणम् उत्तरपदाधिकारे प्रत्ययग्रहणे न तदन्तग्रहणम् अस्ति इति कारणात्। तर्हि हृदयस्य हृत् लेख इति पदं त्यक्त्वा अण् लासयोः हृदयस्य हृत् अण् लासयोः इत्युक्ते हृदयशब्दात् अण् प्रत्यये परे एव हृदादेशः भवति। अण् प्रकृत्यादिक अण्णन्ते परे हृदादेशः न भवति। किं कारणम् अस्मिन् प्रकरणे तदन्तविध्यभावात्। तर्हि किं भवति अन्यत्र हृदादेशः मास्तु परन्तु यदा लेखशब्दः परत्र विद्यते तदानीमपि हृदादेशः नैव स्यात् नैव प्रवर्तेत। तर्हि हृल्लेखः इति रूपं न सिद्ध्येत्। अतः तत्सिद्धये लेख इति पृथक् गृह्णाति हृदयस्य हृत् लेख यदन्लासेषु इति। एवञ्च लेखग्रहणमेव किं ज्ञापकम् अस्मिन् प्रकरणे इत्युक्ते उत्तरपदाधिकारे
प्रत्ययग्रहणविषये तदन्तग्रहणं नास्ति इति ज्ञापयति। हृदयस्य हृल्लेख यदन्लासेषु इत्यत्र लेखग्रहणात् तत्र लेख इति न घञन्तं घञन्तमस्तु इति पृच्छति, न तु अण्णन्तमेव अनभिधान इति तदुक्तम्। इयं च हृदयस्य इति सूत्रे एव भाष्ये स्पष्टा। हृदयस्य हृल्लेख यदन्लासेषु इति सूत्रे एव इयं परिभाषा स्पष्टा इति एतावता समापयति। श्रीगुरुभ्यो नमः।